सम्भाषणं किं वदन्ति इति शृणुमः। सः धनवान् सर्वे तं नवकोटिनारायण इति नामकरणं कृतवन्तः। तस्य समीपे इतोपि धनम् अस्ति, किन्तु किं प्रयोजनं भगिनि? सः दुर्बलः इति अहं श्रुतवती। सः किञ्चिदपि दानं न करोति, किमपि सत्कार्यं न करोति, किन्तु तस्य पत्नी सरस्वतीबाई उत्तमा भक्ता, सा प्रतिदिनं मन्दिरम् आगच्छति। ओ, वयं गृहं गत्वा मन्दिरम् आगच्छामि, शीघ्रम् आगच्छामि। श्रीनिवासनायकस्य गृहं गच्छामः, सः तस्य पत्नी सरस्वत्या सह वसति। नमस्ते महोदय। नमस्ते महोदय। प्रतिदिनं भवान् याचयति, इदानीम् अहं बहिः गच्छामि, श्वः आगच्छतु। हे ब्राह्मण, भवान् किम् इच्छति? माते, मम पुत्रस्य उपनयनं करणीयं, मम समीपे धनं नास्ति, कृपया सहायं करोतु। मम समीपे अपि धनं नास्ति, किन्तु ब्राह्मणस्य साहाय्यं करणीयम्। अस्तु, मम नासिकाभरणं स्वीकरोतु, एतां विक्रीय धनं प्राप्नोमि। अहं मम नासिकाभरणं दत्तवती, किन्तु मम स्वामी पृच्छति चेत् किं वदामि? सत्यं जानाति चेत् सः कुप्यति। हे पुरन्धरविटल, मां रक्ष। ब्राह्मणः वनं वीथिम् आगच्छति। नमस्ते महोदय, एतां नासिकाभरणं विक्रीतुम् इच्छामि, अस्याभूत् अतिन्यूनं भवति, अहं क्रेतुमिच्छामि, किन्तु मम समीपे एकरहितम् अपि नास्ति। हे ब्राह्मण, मम समीपे जण्डुलम् अस्ति, न स्वीकरोति? न महोदय। मम समीपे चणकमस्ति, स्वीकरोति वा? न महोदय, मम पुत्रस्य उपनयनं करणीयम्, अतः पञ्चरथाः आवश्यकम्। ओ, तत्र गच्छतु, हे धनवन्तः। आम्, येषां समीपे अधिकरथाः सन्ति, अतः मूल्यं दातुं शक्नुमः, तत्र गच्छतु। नमस्ते महोदय। नमस्ते। एतां मासिकां इच्छामि, पश्यतु, मम पत्न्याः नासिकाभरणं सदृशमस्ति। अस्तु, पञ्चरथाः स्वीकृत्य नासिकाभरणं ददातु। भवान् मम साहाय्यं कृतवान्, धन्यः धन्यः।
भवत्याः नासिकावरणं अहम् इदानीं माम् एकं ब्राह्मणात् क्रीतवान्। स्वामी क्षम्यतां, भवान् बहिः गतवान्। तस्मिन् समये एकः ब्राह्मणः याचितवान्, अहं मम नासिकावरणं दानं कृतवती, किन्तु अनन्तरं भवान् उच्यति इति ज्ञात्वा अहं पुरन्दरविटलं तीव्रेण प्रार्थनां कृतवती। सः मम नासिकावरणं दत्तवान्, पश्यतु। हे पुरन्दरविटल, अहं मूढः अस्मि, लौकिकविषये ध्यानं दत्त्वा किञ्चिदपि सत्कार्यं न कृतवान्। एतत् सर्वं भवतः परं मम नाम पुरन्दरदासः, भवतः रामसङ्कीर्तने मम शेषजीवनं यापयामि। वयं मन्दिरं गच्छामः।